उपराष्ट्रपतिः जगदीप धनखडः अद्य नवदिल्ल्यां संगीत-नाटक अकादमी पुरस्कारान् प्रदास्यति। देशस्य 84 संख्याकाः कलासमुपासकाः ताम्रपत्रसहितं 1 लाख रूप्यकैः सत्करिष्यन्ते। प्रधानमंत्री नरेंद्र मोदी रविवासरे अर्थात् श्वः नवदिल्ल्यां पीएम विश्वकर्मा इत्यस्याः योजनायाः शुभारम्भं कुर्यात्। योजनायाः उद्देश्यं देशे सर्वत्र ग्राम्यनगरीय क्षेत्रेषु शिल्पिनां च आर्थिकरूपेण सहायता सम्प्रदानम् इति। देशस्य समग्र निर्यातः गतमासे 87 कोट्यधिक $60 मितात्मकः अनुमितः अस्ति। अभियान्त्रिकी सम्बद्धानां वस्तूनां निर्याते प्रतिशतं प्रायः पादोनाष्टमिता वृद्धि जाता। गतमासे वाणिज्यगता हानिः अपि न्यूनायिता। केरलस्य कोझिकोड-नगरे निपाह विषाणोः संक्रमणस्य नियन्त्रणार्थं कठोर नियमाः कार्यान्विताः। समीपस्थं राज्यद्वयं तमिलनाडु कर्णाटकं च अतीव जागरूकं कृतम्। कोझिकोड-स्थितेः नियन्त्रणाय केन्द्रस्य ICMR इत्येतस्याः चिकित्सानुसन्धानसंस्थायाः उच्चस्तरीयं दलं प्रयासपरम्। अथ क्रिकेट क्रीडायाः एशिया चषकस्य अन्तिमायां विशिष्टचतुष्कवर्गीयायां स्पर्धायां बांग्लादेशः भारतं 6 धावनाङ्कैः पराजितवान्। 68,200 धावनाङ्कानां लक्ष्यानुसरणक्रमे भारतीयदलम् अन्ते 6 धावनाङ्कान् अर्जितुं न भवत् समर्थम्। तावत् प्रतियोगितायां भारतस्य प्रथमः पराजयः एषः। श्वः निर्णायकस्पर्धायां प्रविष्टमेव भारतम्। अभिवादे, अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् DD न्यूज़ वार्ता प्रसारणे। अथ विस्तृतीकृताः वार्ताः। संस्कृतिमन्त्रालयः 84 कलाकारेभ्यः अद्य नवदिल्ल्यां संगीत-नाटक अकादमी पुरस्कारान् प्रदास्यति। उपराष्ट्रपतिः जगदीप धनखडवर्यः विज्ञानभवने एतान् पुरस्कारान् प्रदास्यति। अवधेयास्पदमस्ति यत् संस्कृतिमन्त्रालयः देशस्य 75 वर्षाधिकायुर्वर्गस्य तादृशेभ्यः कलाकारेभ्यः एतान् पुरस्कारान् प्रदास्यति ये हि साम्प्रतं राष्ट्रीयस्तरे न कथमपि सम्मानं प्राप्तवन्तः। संगीत-नाटक अकादमी इत्येषा संस्था उक्तवती यत् एतेषां कलाकाराणां चयनं भारतस्य समृद्धविविधसंस्कृतिं दर्शयति। सम्मानस्य अन्तर्गतं कलाकारेभ्यः ताम्रपत्राङ्गवस्त्रसहितः 1 लाख मुद्राराशिः प्रदास्यते। प्रधानमंत्री नरेंद्र मोदी श्वः अर्थात् सेप्टेम्बर् मासस्य 17 दिनाङ्के विश्वकर्मा जयन्त्याः अवसरे पीएम विश्वकर्मा योजना इत्यस्याः शुभारम्भं कुर्यात्। एषः कार्यक्रमः नवदिल्लीस्थिते इंडिया इंटरनेशनल कन्वेंशन सेंटर इत्यत्र आयोजयिष्यते। पीएम विश्वकर्मा योजना इत्यस्याः उद्देश्यं न केवलं देशस्य ग्रामीणनगरीयक्षेत्रस्थभ्यः श्रमिकेभ्यः च आर्थिकतया समर्थनप्रदानमस्ति, प्रत्युत स्थानीयोत्पादैः कला शिल्पादिभिः माध्यमेन शताब्दीतः पुरातनपरम्परा संस्कृतेः विविधरिक्थस्य च पुनरुद्धारसमृद्धीकरणमपि अस्ति। अवधेयास्पदमस्ति यत् प्रधानमन्त्री नरेंद्र मोदी पारम्परिकशिल्पादिकार्येषु लग्नानां श्रमिकाणां सहायतायै तेषां हितं च ध्यात्वा सततं चिन्तयति। 18 पारम्परिकशिल्पकाराणां श्रमिकाणां च समावेशनपरायाः एतस्याः पीएम विश्वकर्मा योजनायाः मुख्यम् उद्देश्यम् उत्पादसेवादीनां सुलभताप्रदानम् अथ गुणवत्तायां परिष्कारप्रवर्धनम् अस्ति। प्रधानमंत्री नरेंद्र मोदी रविवासरे दिल्लीस्थिते द्वारका क्षेत्रे इंडिया इंटरनेशनल कन्वेंशन एक्सपो सेंटर इत्येतां यशोभूमिं राष्ट्राय समर्पयिष्यति। अत्रान्तरे प्रधानमंत्री मोदी दिल्ली एयरपोर्ट मेट्रो एक्सप्रेस लाइन इत्यत्र द्वारका पट्टिकायाः विस्तारकार्यमपि उद्घाटयिष्यति। अवधानयोग्यं यत् यशोभूमि इत्यत्र स्थले विश्वस्तरीयोपवेशनानि, सम्मेलनानि, प्रदर्शन्यः च आयोजयिष्यन्ते। भारतस्य प्रधानमंत्री नरेंद्र मोदी अद्यापि जागतिकनेतृषु लोकप्रियतायाः दृष्ट्या शीर्षस्थानम् अधिराजते। अमेरिकीयसंस्थया मॉर्निंग कंसल्ट इत्येतया 22 देशेषु कृतस्य सर्वेक्षणस्य अनुसारं प्रधानमंत्री नरेंद्र मोदी प्रतिशतं 67 मितम्
अनुमोदनाङ्कान् प्राप्य विश्वस्य लोकप्रियनेतृषु शीर्षस्थाने राजते। मॉर्निंग कंसल्ट इत्येतया संस्थया प्रकाशितस्य ग्लोबल लीडर अप्रूवल रेटिंग इत्यस्य अनुसारं संयुक्तराज्यामेरिकीयः राष्ट्रपतिः जो बाइडेन, यूनाइटेड किंगडम इत्यस्य प्रधानमन्त्री ऋषि सुनक इत्यसौ च स्वस्वदेशे प्रधानमन्त्रिणः नरेन्द्र मोदिनः बहुपृष्ठतः स्तः। वस्तुतः मॉर्निंग कंसल्ट इत्येतया सेप्टेम्बर मासस्य 6 दिनाङ्कतः 12 दिनाङ्कं यावत् नाम एकसप्ताहं यावत् विश्वस्य 22 देशेभ्यः आकलनानां संग्रहः कृतः। तेषां माध्यभूतं मानाङ्कनं च एतया संस्थया प्रकाशितमस्ति। प्रत्येकदेशे केवलं वयस्काः नागरिकाः एव स्वदेशस्य नेतारम् अनुमोदयितुम् अस्वीकर्तुं वा प्रार्थ्यन्ते इति विशेषः। यद्यपि देशानुसारं सन्दर्शस्वरूपं भिन्नायते इत्यपि अत्र अवधातव्यम् एव। देशस्य कुलनिर्यातः गतमासे 87 कोट्यधिक $60 मितात्मकः अनुमितः अस्ति। अत्र अभियान्त्रिकी सम्बद्धानां वस्तूनां निर्याते प्रतिशतं प्रायः पादोनाष्टमिता वृद्धिः जाता। गतमासे तावत् वाणिज्यगता हानिः अपि न्यूनाङ्किता। रक्षाधिग्रहण परिषद प्रायः 45,000 कोटि रूप्यकान् वितान् नवसंख्याकान् धनसम्बद्धान् अधिग्रहण प्रस्तावान् अनुमोदितवती। रक्षामन्त्रिणः राजनाथसिंहस्य अध्यक्षतायां परिषदः उपवेशनं सम्पन्नम् अभवत्। आत्मनिर्भर भारतस्य लक्ष्यम् अवाप्तुम् अधिग्रहणरूपाणि एतानि सर्वाणि क्रयणानि भारतीय विक्रेतृभ्यः एव करिष्यन्ते इति अत्र विशेषः। परिषदे सा सुदृढानां बहुउद्देश्यान्वितानां योद्धृवाहनानाम् एकीकृत निरीक्षण व्यवस्थायाः च क्रयणार्थमपि अनुमोदनं कृतवती। यत्र शतघ्नीनाम् उन्नतोन्नतानाम् आधुनिकतेजोन्वेषि यन्त्राणां च व्यवस्थापनम् अन्तर्भवति। रक्षाधिग्रहण परिषद नौसैन्यबलाय अत्युन्नतानां सर्वेक्षणपराणां जलपोतानाम् अपि क्रयणस्य अनुमोदनं विहितवती। स्वदेशे विकसितानाम् अल्पदूरे अवस्थितानां लक्ष्याणां विध्वंसने सामर्थ्ययुतानां वायुतः धरातलं यावत् प्रहारक्षमता संयुतानां ध्रुवास्त्राक्षप्रक्षेपणास्त्राणामपि क्रयणाय स्वीकृतिः परिषदा प्राप्ता अस्ति। हिन्दुस्तान एरोनॉटिक्स लिमिटेड इत्येतेन सम्बद्धैः उपकरणैः सह 12 संख्याकानां सुखोई 30 इत्याख्यानां विशेषयोद्धृविमानानां क्रयणार्थमपि स्वीकृतिः एतया परिषदा एव प्रदत्ता अस्ति। उपवेशने तावत् रक्षामन्त्री राजनाथसिंहः अवदत् यत् अधुना स्वदेशीकरणं प्रति द्रुतगत्या व्यवहर्तुं समयविशेषः आगतः अस्ति इति। सः अत्र अवदत् यत् स्वदेशे परिकल्पिताभ्यः विकसिताभ्यः निर्मिताभ्यः परियोजनाभ्यः प्रतिशतं 50 मितानां स्वदेशस्तरीय सामग्रीणां व्यवहारसीमायाः स्थाने न्यूनातिन्यूनं प्रतिशतं 60तः 65 मितं स्वदेशस्तरीय सामग्रीणां व्यवहरणलक्ष्यं स्थापनीयमस्ति अस्माभिः इति। आयुष्मान भव इत्यस्य अभियानस्य अन्तर्गतम् अद्य उत्तरप्रदेशस्य आगरा नगरे सहस्राधिकजनाः अङ्गदानसङ्कल्पं सन्धारयिष्यन्ति। अत्रान्तरे अङ्गदानपञ्जीकरणस्य अनावरणमपि करिष्यते। केन्द्रीयस्वास्थ्यमन्त्रिणः डॉक्टर मनसुख माण्डवियायाः स्वास्थ्य राज्यमन्त्रिणः प्रोफेसर SP सिंह वघेलस्य उपस्थितौ आगरा नगरे आयोजयिष्यमाणस्य अङ्गदानसङ्कल्पस्य नेतृत्वं करिष्यति। सममेव स्वास्थ्यमन्त्री 23 संख्याकानाम् एकीकृत सार्वजनिक स्वास्थ्य प्रयोगशालानां सार्वजनिक स्वास्थ्यैकांशानाम् आधारशिलाम् अपि स्थापयिष्यति। अंगदानाय पञ्जीकरणार्थं केवलम् आधारसङ्ख्या अथ आधारपत्रेण सम्बद्धा दूरभाषासङ्ख्या एव आवश्यकी अस्ति। इतः अनन्तरम् आवश्यकस्वास्थ्यसेवानां पर्याप्तसङ्कलनाय सेवापखवाडा इत्येतत् आचरिष्यते। यदि अद्य आरभ्य आगामि मासस्य 2 दिनाङ्कं यावत् सञ्चालयिष्यते। सेवापक्षस्य मुख्यम् उद्देश्यः भौगोलिकबाधानां समाधानपुरस्सरं प्रतिग्रामं व्यापकस्वास्थ्यसमीक्षणपरः विस्तारः अस्ति। अवधेयास्पदमस्ति यत् राष्ट्रपतिपदासीना द्रौपदी मुर्मुः सेप्टेम्बर मासस्य 13 दिनाङ्के आयुष्मान भव इत्यस्य अभियानस्य उद्घाटनं कृतवती आसीत्।
सूचना प्रसारण युव प्रकरण खेल मंत्री अनुराग सिंह ठाकुरः गतदिने मुम्बईनगरे आयोजिते एकस्मिन् कार्यक्रमे चल मन वृन्दावन कॉफी टेबल बुक इत्येतस्य पुस्तकस्य अनावरणं कृतवान्। एतस्य पुस्तकस्य लेखकः सम्पादकः च अशोक बंसलः अस्ति। एतत् बिम्स्टेक फाउण्डेशन इत्येतस्याः संस्थायाः अध्यक्षः हरिवंशः चतुर्वेदी प्रकाशितवान्। मथुरातः सांसदपदासीना हेमा मालिनी चल मन वृन्दावन इत्येतस्य मुख्य संपादिका अस्ति। पुस्तके यत्र ब्रजक्षेत्र गोवर्धन नंदग्राम बरसाना मथुरादिक्षेत्राणां 84 क्रोश इत्येतेषां विषये सविस्तरं विज्ञापितम् अस्ति। अत्र क्षेत्रेषु होलिकोत्सवायोजनशैली अपि वर्णिता अस्ति। केन्द्रगतं नरेन्द्रमोदी प्रशासनं निरन्तरं विकासकार्याणि तीव्रीकर्तुं सर्वथा च सन्नद्धम् आरक्ष्यते यदि लाभाः अपि सर्वाणि राज्यानि अवाप्नुवन्ति। ह्यः छत्तीसगढ़ यात्राक्रमे तत्र प्राप्तः प्रधानमन्त्री नरेन्द्रमोदी राज्याय बहूनि उपायनानि प्रदत्तवान्। अथ सर्वमेतदालक्ष्य राज्यस्य उपमुख्यमन्त्री टी.एस. सिंहः अपि प्रधानमन्त्रिणः प्रशंसां कृतवान्। रेल कॉरिडोर, 9 क्रिटिकल केयर ब्लॉक, सिकल सेल के ग्रसित नागरिकों को उनकी बेहतर पहचान और बेहतर उपचार के लिए जो कार्ड का सिलसिला चालू है, उसमें आज आपने अपनी उपस्थिति से गति दी है। छत्तीसगढ़ राज्यस्य उपमुख्यमंत्री टी.एस. सिंहः अवदत् यत् प्रधानमन्त्रिणा सह कार्यं सम्पादयता तेन कदाचिदपि भेदभावः न अनुभूतः इति। वस्तुतः राज्यस्य विकासमुद्दिश्य नूनं केन्द्रप्रशासनेन मित्रवत् सर्वम् अनुष्ठीयमानं च अस्ति। मेरे अनुभव में मैंने भेदभाव महसूस नहीं किया। राज्य से हम लोगों ने अगर काम किया और मांगा तो बतौर हक, बतौर एक साथी केंद्र सरकार की ओर से कभी हाथ तंग नहीं रहे। और मेरा विश्वास है कि आने वाले समय में इस देश को, इस प्रदेश को मिलकर अपनी संघीय ढांचे की व्यवस्था में निरंतर हम आगे बढ़ाते रहेंगे। चाहे वो स्वास्थ्य का क्षेत्र हो, चाहे शिक्षा का क्षेत्र हो, चाहे औद्योगिकीकरण का क्षेत्र हो, चाहे रोजगार का क्षेत्र हो, सभी क्षेत्रों में ये साझा भागीदारी से हम विकास सतत करते रहेंगे। महाराष्ट्रे ठाणे जनपदस्य डोंबिवली क्षेत्रे गतसायं त्रितलीयं भवनं ध्वंसितं, येन एकः जनः मृत्युमुपगतः। भवनस्य ध्वंसनेन निकटस्थाः अन्ये आवासाः अपि ध्वंसिताः। दुर्घटनायाः सूचनां प्राप्य अग्निशमनविभागीयं दलं दुर्घटनास्थलं प्राप्तवत्। दलेन भवनभ्रंशे निरुद्धः नीललोधिया तदीयपत्नी दीप्ति लोधिया च उपचाराय चिकित्सालयं प्रापिते, यत्र उपचार्यमाणः सुनीललोधिया निधनं गतः। कल्याणे डोंबिवली नगरनिगमस्य सहायकायुक्तपदासीन सोनमदेश मुखस्य अनुसारं नगरनिगमेन समस्याजनक घोषिते तत्र भवने 40 परिवाराः निवसन्ति स्म। परिवारेभ्यः गृहत्यागाय नगरनिगमेन अधिसूचना अपि प्रदत्ता आसीत्। तावत् साम्प्रतमपि नगरनिगमस्य दलं तत्र दुर्घटनास्थले साहाय्योद्धारकर्मणि संलग्नम् अस्ति। एशिया चषक प्रतियोगितायाः अन्तिमे सुपर 4 इत्येतस्मिन् समूह विशिष्टे द्वन्द्वे बांग्लादेशेन भारतं 6 धावनाङ्कैः पराजितं। स्पर्धाक्रमे प्रथमं क्रीडता बांग्लादेशेन 65,265 धावनाङ्काः अर्जिताः आसन्। प्रत्युत्तरे भारतीयं दलं 59,200 धावनाङ्कानां समर्जने एव सफलतां प्राप्तवत्। प्रतियोगितायां भारतस्य यद्यपि प्रथमः पराजयः एषः, तथापि श्वः निर्णायकस्पर्धायां प्रविष्टमेव भारतम्। प्रियदर्शकाः, अद्य सायं 6:30 भवन्तः निभालयितुं शक्नुवन्ति वार्तावल्याः अभिनवम् अङ्कम्। घोराणि कर्माणि सुदारुणानि। वैज्ञानिकाः नूनं भारतम् इतोपि गर्वान्वितं कुर्वन्ति। संस्कृतवाङ्मयस्थं सूर्यस्य विश्लेषणं प्रमाणयति यत् भारतीय ज्ञान परंपरायां सूर्य विषयकं चिंतनं सार्वकालिकम् आसीत्। चाणक्य ने तो अर्थशास्त्र लिखा, लेकिन केवल अर्थ नहीं बल्कि धर्म बेस्ड अर्थ। देव देव कलयामि ते चरणाम्बुज सेवनम्।
एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।